कृते कर्मणि चेत् सिद्धिर् विपरीता यदा भवेत् वैगुण्यं कल्पनीयं स्यात् प्राज्ञै पण्डितमौलिभिः वैगुण्यं कल्पनीयं स्यात् प्राज्ञै पण्डितमौलिभिः तत्कर्म बहुधा प्रोक्तं वेद्वद्भिः कर्मकारिभिः कर्तृभेदान् मन्त्रभेदात् द्रव्यभेदात् तथा पुनः यथा मघवता पूर्वं विश्वरूपो वृतो गुरुः विपरीतं कृतं तेन कर्म मातृहिताय वै देवेभ्यो दानवेभ्यस्तु स्वस्तीत्युक्त्वा पुनः पुनः असुरामातृपक्षीयाः कृतं तेषां च रक्षणम् दैत्यान् दृष्ट्वातिसम्पुष्टां चकोपमघवा तदा शिरांसि तस्य वज्रेण चिच्छेदतरसा हरिः क्रियावैगुण्यमत्रैव कर्तृभेदादसंशयं नो चेत् पञ्चालराजेन रोषेणापि कृता क्रिया भारद्वाजविनाशाय पुत्रस्योत्पादनाय च द्रष्टुद्युम्न समुत्पन्नो वेदि मध्यानिच्छ द्रौपदी पुरा दशरथेनापि पुत्रेष्टेस्तु कृता यदा अपुत्रस्य सुतास्तस्य चत्वारः सम्प्रजज्ञिरे अथ क्रिया कृता युक्त्या सिद्धिद्धा सर्वथा भवेत् अयुक्त्या विपरीता स्यात् सर्वथा नृपसत्तम पाण्डवानां यथा यज्ञे किञ्चिद्वैगुण्ययोगतः विपरीतं फलं प्राप्तं निर्जितास्ते दुरोदरे सत्यवादी तथा राजन् धर्मपुत्रो युधिष्ठिरः द्रौपदी च तथा साध्वी तथान्येऽप्यनुजा शुभाः कृद्रव्योगाद्वैगुण्यं समुत्पन्नं मखेत्तव साभिमानै कृताद्वापि दूषणं समुपस्थितं सात्विकस्तु महाराज दुर्लभो वै मखस्मृतः वैकानसमुनीनां हि विहितोऽसौ महामखः सात्विकं भोजनं ये वै नित्यं कुर्वन्ति तापसाः न्यायर्जितञ्च वन्यञ्च तथा ऋष्यं सुसंस्कृतं पुरोढाशपरा नित्यं वियोपामन्त्रपूर्वकाः श्रद्धाधिकामखाराजन् सात्विका परमा स्मृताः राजसा द्रव्यबहुला स्यूपाश्च सुसंस्कृताः क्षत्रियाणां विषाञ्चैव साभिमानाश्च वै मखाः तामसा दानवानां वै सक्रोधा मदवद्वर्धकाः सामर्षा संस्कृता क्रूरा मखा प्रोक्ता महात्मभिः
मुनीनां मोक्षकामानां विरक्तानां महात्मनां मानसस्तु स्मृतो यागः सर्वसाधनसंयुतः अन्येषु सर्वयज्ञेषु किञ्चिन्न यूनं किञ्चिन्यूनं भवेदपि द्रव्येण श्रद्धया वापि क्रियया ब्राह्मणैस्तथा देशकालपृथग्द्रव्यसाधनैस्सकलैस्तथा नान्यो भवति पूर्णो वै तथा भवति मानसः प्रथमं तु मनःशोध्यं कर्तव्यं गुणवर्जितं शुद्धे मनसि देहो वै शुद्ध एव न संशयः इन्द्रियार्थ परित्यक्तं यदा जातं मनःशुचि तदा तस्य मकस्यासौ प्रभवेदधिकारवान् तदासौ मण्डपं कृत्वा बहुयोजनविस्तृतं स्तम्भैश्च विपुलैश्लक्ष्णैर्यज्ञियद्रुमसम्भवैः वेदीं च विशदां तत्र मनसा परिकल्पयेत् अग्नयोऽपि तथा स्थाप्य विधिवन्मनसा किल ब्राह्मणानां च वरणं तथैव प्रतिपाद्य च ब्रह्माध्वर्युस्तथा होता प्रस्तोता विधिपूर्वकम् उद्गाता प्रतिहर्ता च सभ्याश्चान्ये यथा विधि पूजनीया प्रयत्नेन मनसैव द्विजोत्तमाः प्राणोपानस्तथाव्यानः समानो दान एव च पावका पञ्च एवैते स्थाप्य वेद्यां विधानतः गार्हपत्यस्तदा प्राणोपानश्चाहवणीयकः दक्षिणाग्निस्तथा व्यानः समानश्चावसत्यकः सभ्योदानसं स्मृता ह्येते पावका परमोत्कटाः द्रव्यं च मनसा भाव्यं निर्गुणं परमं शुचि मन एव तदा होत यजमानस्तथैव तत् यज्ञाधिदेवता ब्रह्म निर्गुणं च सनातनम् फलदा निर्गुणाशक्ति सदा निर्वेददा शिवा ब्रह्म विद्या किला धारा व्याप्य सर्वत्र संस्थिता तदुद्देशेन तद्द्रव्यं युने प्राणाग्निषु द्विजः पश्चाच्चित् तं निरालम्बं कृत्वा प्राणानपि प्रभो कुण्डलीमुखमार्गेण हुणेद्ब्रह्मणि शाश्वते स्वानुभूत्या स्वयं साक्षात् स्वात्मभूतां महेश्वरीं समाधिनैव योगेन ध्यायेच्छेतस् यनाकुलः सर्वभूतस्मात्मानं सर्वभूतानि चात्मनि।